नमस्तुभ्यं प्रसीद मम भास्करा दिवाकर नमस्तुभ्यम् प्रभाकर नमोऽस्तु ते सप्ताश्वरधमारूढम् प्रचण्डं कश्यपात्मजन् श्वेतपद्मधरं देवम् तं सूर्यं प्रणमाम्यहम् लोहितं रथमारूढं सर्वलोकपितामहं महापापहरं देवं तं सूर्यं प्रणमाम्यहम् त्रैगुण्यं च महासूरं ब्रह्मविष्णुमहेश्वरं महापापहरं देवं संसूर्यं प्रणमाम्यहम् बृंहितं तेजसां पुञ्जं वायुराकाशमेव च प्रभुस्त्वं सर्वलोकानां तं सूर्यं प्रणमाम्यहम् बन्धूकपुष्पसं काश्यं हारकुण्डलभूषितम् एकचक्रधरं देवम् ं सूर्यं प्रणमाम्यहम् तं सूर्यं महातेजः प्रदीपनम् महापापहरं देवं तं सूर्यम् प्रणमाम्यहम् श्रीविष्णुं जगतां नाथम् ज्ञानविज्ञानमोक्षदम् महापापहरं देवम् तं सूर्यं प्रणमाम्यहम् सूर्याष्टकं पठे नित्यं गृहपीडप्रणाशनम् पुत्रो लभते पुत्रम् दरिद्रो धनवान् भवेत् अमिषम् मधुपानम् च यः करोति रवेदिने सप्त जन्म भवेद्रोगी जन्म जन्म दरिद्रता शीतैल मधु त्यजन्ति रविर्धिने न व्याधि शोका दारिद्र्यं सूर्यलोकम सगच्छति भूदरासन एडगल मुन्देत्तोळे ಏಕಪಾದ ಪ್ರಸರಣಾಸನ ಪಾದ ಹಸ್ತ ನಮಸ್ಕಾರಾಸನ ಹಂಗೆ ಕಂಟಿನ್ಯೂ ಮಾಡಬೇಕು